अकारान्त पुल्लिङ्ग रामशब्दः। रामः रामौ रामः रामं रामौ रामान् रामेण रामाभ्यां रामैः रामाय रामाभ्यां रामेभ्यः रामात् रामाभ्यां रामेभ्यः रामस्य रामयोः रामाणां रामे रामयोः रामेषु हे राम हे रामौ हे रामः। रामशब्दवत् अकारान्त पुल्लिङ्गः राम कर घट मानव मयूर पीक नृप मूषिक मार्जार भृत्य काक एवं शब्दाः भवन्ति। पुनः अकारान्त नित्य बहुवचनान्त शब्दाः भवन्ति। दार प्राण लाज अक्षत।